दक्षविद्याधरोरगैः। सेव्यमानं सदा चारु कोटिसूर्यसमप्रभम्। ध्यायेन्नारायणं देवं चतुर्वर्गफलप्रदम्। जय कृष्ण जगन्नाथ जय सर्वाधिनायकः। जयाशेष जगद्वन्द्य पादाम्भोज नमोऽस्तु ते। युधिष्ठिर उवाच यस्य प्रसादात्तु सर्वं यस्तु विष्णुपरायणः। यस्तु धाता विधाता च यस्य सत्यं परो भवेत्। यस्य मायामयं जालं त्रैलोक्यं सचराचरम्। मर्त्यांश्च मृगतृष्णायां भ्रामयत्यपि केवलम्। नमाम्यहं जगत्प्रीत्या नाम।